कामाक्षि देव्यम्ब दवार्द्रदृष्ट्या मूकस्वयं मूककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु शृणोषि कच्चिद् ध्वनिरुत्थितोऽयं मृदङ्गभेरीपटहानकानां वेदध्वनिं शिक्षित भूसुराणां शृणोषि भद्रे कुरु सुप्रभातं शृणोषि भद्रे ननुशङ्खघोषं वैतालिकानां मधुरं च गानं शृणोषि मातः पिककुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातं मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः द्रष्टुं त्वदीयवदनं भगवान् दिनेशो यायाति देवि सदनं कुरु सुप्रभातं पश्याम्ब केचिदधृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचित् शुभाङ्ग्यो ननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातं हेरी मृदङ्गपणवानक वाद्यहस्ताः स्वोतुं महेशदयिते स्तुतिपाठकास्त्वां तिष्ठन्ति देवि समयं तव काङ्क्षमाणाः ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातं मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलं प्रभातं जातं महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानां झल् झल् ध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहं कुरु सुप्रभातं वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वम्बरडम्बरं गिरिसुता गङ्गा च गङ्गाजलं काळीताळयुगं मृदङ्गयुगलं बृन्दा च नन्दा तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनद्यां नैको हि गन्तुमनघे रमते दयार्द्रे ह्युत्तिष्ठ देवि शयनात् कुरु सुप्रभातं पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषां जनानां कुरु सुप्रभातं लावण्यशेवधिमवेक्ष्य चिरं त्वदीयं कन्दर्पदर्पदलनोऽपि वशं गतस्ते कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातं गाङ्गेयतोयम वागाख्यमुनीश्वरास्त्वां गङ्गाजलैः स्नपयितुं बहवो घटांश्च धृत्वा शिरस्सु भवतीम् अभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातं मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृता विरचितानि
मनोहराणि माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातं काञ्चीकलापपरिरम्भ नितम्बबिम्बं काश्मीरचन्दनविलेपित कण्ठदेशं कामेशचुम्बितकपोल मुदारनासं द्रष्टुं सिताः वयमये कुरु सुप्रभातं मन्दस्मितं विमलचारुविशालनेत्रं कण्ठस्थलं कमलकोमलगर्भगौरं चक्राकिदं च युगलं पदयोर्मृगाक्षी द्रष्टुं स्थिताः वयमये कुरु सुप्रभातं मन्दस्मितं त्रिपुरनाशकरं पुरारेः कामेश्वरप्रणयकोपहरं स्मितं ते मन्दस्मितं विपुलहासमवीक्षितुं ते मातस्थिताः वयमये कुरु सुप्रभातं माता शिशूनां परिरक्षणार्थं न चैव निद्रा वशमेति लोके मातात्रयाणां जगतां गतिस्त्वं सदा विनिद्रा कुरु सुप्रभातं मातर्मुरारि कमलासनवन्दिताङ्ग्र्याः हृद्यानि दिव्यमधुराणि मनोहराणि श्रोतुं तवाम्बवचनानि शुभप्रदानि द्वारे स्थिताः वयमये कुरु सुप्रभातं दिगम्बरो ब्रह्मकपालपाणिः विकीनकेशः फणिवेष्टिताङ्गः तथापि मातस्तव देवि संगात् महेश्वरोऽभूत् कुरु सुप्रभातम् अयि तु जननि दस्तस्तन्यपानेन देवी द्रविडशिशुरभूद्वै ज्ञानसम्पन्नमूर्तिः द्रविडतनयभुक्त क्षीरशेषं भवानी वितरसि यदि मातः सुप्रभातं भवेन्मे जननि तव कुमारस्तन्यपान प्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानी प्रणवपदविशेषं बोधयामास देवी यदि मयि च कृपाते सुप्रभातं भवेन्मे त्वं विश्वनाथस्य विशालनेत्रा हालास्य नाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेशजाये कुरु सुप्रभातम् श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिभरितः फलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थी तिष्ठत्ययं यतिवरो मम सुप्रभातम् एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादि गुरुवर्य समर्चिताङ्घ्रिं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम् दुरितशमनदक्षौ मृत्युसन्तासदक्षौ चरणमुपगतानां मुक्तिदौ ज्ञानदौ तौ अभयवरदहस्तौ द्रष्टुमम्बस्थितोऽहं त्रिपुरदलनजाये सुप्रभातं ममार्ये मातस्तदीयचरणं हरिपद्मचाद्यैः वन्द्यं रथाङ्गसरसीरुग शङ्खचिह्नं द्रष्टुं च योगिजनमानस राजहंसं द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातं पश्यन्तु केचिद्वदनं त्वदीयं स्तुवन्तु कल्याण गुणां सवान्ये नमन्तु पादाब्ज युगं त्वदीयाः द्वारि स्थितानां कुरु सुप्रभातं केचित् सुमेरो शिखरेति तुङ्गे
केचिन्मणिद्वीपवरे विशाले पश्यन्तु केचित् त्वमृताब्धिमध्ये पश्याम्यहं त्वामिह सुप्रभातम् शम्भोर्वामाङ्कसंस्थां शशिनिभवदनां नीलपद्मायताक्षीं श्यामाङ्गां चारुहासां निबिडतरकुचां पक्वबिम्बाधरोष्टिं कामाक्षीं कामदात्रीं कुटिलकचभरां भूषणैर्भूषिताङ्गीं पश्याम सुप्रभाते प्रणतजनिमताम् अद्य नः सुप्रभातम् कामप्रदा कल्पतरुर्विभासि नान्या गतिर्मे ननु चातकोऽहं वर्षस्य मोघः कनकाम्बुधाराः काश्चित्तु धाराः मयि कल्पयाशु त्रिलोचनप्रियां वन्दे वन्दे त्रिपुरसुन्दरीं त्रिलोकनायिकां वन्दे सुप्रभातं ममाम्बिके कामाक्षि देव्यम्ब तवार्द्रदृष्ट्या कृतं मयेदं खलु सुप्रभातं सद्यः फलं मे सुखमम्बलब्धं तथा च मे दुःखदशा गता हि एवा प्रभाते पुरस्तस्तवार्ये पठन्ति भक्त्या ननु सुप्रभातं शृण्वन्ति एव त्वयि बद्धचित्ताः तेषां प्रभातं कुरु सुप्रभातं शुभम्।